सत्यनारायणाष्टकम्। आदिदेवं जगत्कारणं श्रीधरं लोकनाथं विभुं व्यापकं शङ्करम् सर्वभक्तेष्टदं मुक्तिदं माधवं सत्यनारायणं विष्णुमीशं भजे। सर्वदा लोककल्याणपारायणं देवगोपीपृच्छार्थसद्विग्रहम् दीनहीनात्मभक्ताश्रयं सुन्दरं सत्यनारायणं विष्णुमीशं भजे। दक्षिणे यस्य गङ्गा शुभाशोभते राजते सा यस्य वामे सदा य प्रसन्नाननो भाति भव्यश्च तं सत्यनारायणं विष्णुमीशं भजे। संकटे संगरेयं जना सर्वदा स्वात्मविनाशनाय स्मरेत् पीडिता गुणकृत्यो भवेत् यत्र सादाच्च तं सत्यनारायणं विष्णुमीशं भजे। वाञ्छितं दुर्लभं यो ददाति प्रभु साधवे स्वात्मभक्ताय भक्तिप्रिया सर्वभूताश्रयं तं हि विश्वम्भरं सत्यनारायणं विष्णुमीशं भजे। ब्राह्मणः साधु वैश्यश्च तुङ्गध्वजो ये भवन्ति श्रुता यस्य भक्त्यामरा लीलया यस्य विश्वं ततं तं विभुं सत्यनारायणं विष्णुमीशं भजे। येन च ब्रह्मबालतृणं धार्यते सृज्यते पाल्यते सर्वमेतज्जगत् भक्तभावप्रियं श्रीदयासागरं सत्यनारायणं विष्णुमीशं भजे। सर्वकामप्रदं सर्वदा सत्प्रियं वन्दितं देववृन्दैर्वनीन्द्रार्चितं पुत्रपौत्रादि सर्वेष्टदं शाश्वतं सत्यनारायणं विष्णुमीशं भजे। अष्टकं सत्यदेवस्य भक्त्या नरा भावयुक्तो मुदाय स्त्रीसन्ध्यं पठेत् तस्य नश्यन्ति पापानि तेनाग्निना इन्धनानीव शुष्कानि सर्वाणि वै। आदिदेवं जगत्कारणं श्रीधरं लोकनाथं विभुं व्यापकं शङ्करम् सर्वभक्तेष्टदं मुक्तिदं माधवं सत्यनारायणं विष्णुमीशं भजे। सर्वदा लोककल्याणपारायणं देवगोपीपृच्छार्थसद्विग्रहम् दीनहीनात्मभक्ताश्रयं सुन्दरं सत्यनारायणं विष्णुमीशं भजे। दक्षिणे यस्य गङ्गा शुभाशोभते राजते सा यस्य वामे सदा य प्रसन्नाननो भाति भव्यश्च तं सत्यनारायणं विष्णुमीशं भजे। संकटे संगरेयं जना सर्वदा स्वात्मविनाशनाय स्मरेत् पीडिता गुणकृत्यो भवेत् यत्र सादाच्च तं सत्यनारायणं विष्णुमीशं भजे। वाञ्छितं दुर्लभं यो ददाति प्रभु साधवे स्वात्मभक्ताय भक्तिप्रिया सर्वभूताश्रयं तं हि विश्वम्भरं सत्यनारायणं विष्णुमीशं भजे।
ब्राह्मणाः साधु वैश्यश्च तुङ्गध्वजो ये भवन्ति श्रुता यस्य भक्त्यामरा लीलया यस्य विश्वं ततं तं विभुं सत्यनारायणं विष्णुमीशं भजे येन च ब्रह्मबालतृणं धार्यते सृज्यते पाल्यते सर्वमेतज्जगत् भक्तभावप्रियं श्रीदयासागरं सत्यनारायणं विष्णुमीशं भजे सर्वकामप्रदं सर्वदा सत्प्रियं वन्दितं देववृन्दैर्वनीन्द्रार्चितम् पुत्रपौत्रादि सर्वेष्टदं शाश्वतं सत्यनारायणं विष्णुमीशं भजे अष्टकं सत्यदेवस्य भक्त्या नरा भावयुक्तो मुदाय स्त्रीसन्ध्यं पठेत् तस्य नश्यन्ति पापानि तेनाग्निना इन्धनानि शुष्कानि सर्वाणि वै आदिदेवं जगत्कारणं श्रीधरं लोकनाथं विभुं व्यापकं शङ्करं सर्वभक्तेष्टदं मुक्तिदं माधवं सत्यनारायणं विष्णुमीशं भजे सर्वदा लोककल्याणपारायणं देवगोपीपृच्छार्थसद्विग्रहम् दीनहीनात्मभक्ताश्रयं सुन्दरं सत्यनारायणं विष्णुमीशं भजे दक्षिणे यस्य गङ्गा शुभाशोभते राजते सारमा यस्य वामे सदा य प्रसन्नाननो भाति भव्यश्च तं सत्यनारायणं विष्णुमीशं भजे सङ्कटे सङ्गरे यं जना सर्वदा स्वात्मविनाशनाय स्मरेत् पीडिता पूर्णकृत्यो भवेत् यत्प्रसादाच्च तं सत्यनारायणं विष्णुमीशं भजे वाञ्छितं दुर्लभं यो ददाति प्रभु साधवे स्वात्मभक्ताय भक्तिप्रिया सर्वभूताश्रयं तं हि विश्वम्भरं सत्यनारायणं विष्णुमीशं भजे ब्राह्मणाः साधु वैश्यश्च तुङ्गध्वजो ये भवन्ति श्रुता यस्य भक्त्यामरा लीलया यस्य विश्वं ततं तं विभुं सत्यनारायणं विष्णुमीशं भजे येन च ब्रह्मबालतृणं धार्यते सृज्यते पाल्यते सर्वमेतज्जगत् भक्तभावप्रियं श्रीदयासागरं सत्यनारायणं विष्णुमीशं भजे सर्वकामप्रदं सर्वदा सत्प्रियं वन्दितं देववृन्दैर्वनीन्द्रार्चितं पुत्रपौत्रादि सर्वेष्टदं शाश्वतं सत्यनारायणं विष्णुमीशं भजे अष्टकं सत्यदेवस्य भक्त्या नरा भावयुक्तो मुदाय स्त्रीसन्ध्यं पठेत् तस्य नश्यन्ति पापानि तेनाग्निना इन्धनानि शुष्कानि सर्वाणि वै आदिदेवं जगत्कारणं श्रीधरं लोकनाथं विभुं व्यापकं शङ्करं सर्वभक्तेष्टदं मुक्तिदं माधवं सत्यनारायणं विष्णुमीशं भजे सर्वदा लोककल्याणपारायणं
देवगोपीपृच्छार्थसद्विग्रहम् दीनहीनात्मभक्ताश्रयं सुन्दरं सत्यनारायणं विष्णुमीशं भजे दक्षिणे यस्य गङ्गा शुभाशोभते राजते सारमायस्य वामे सदा यप्रसन्नाननो भाति भव्यश्च तं सत्यनारायणं विष्णुमीशं भजे सङ्कटे सङ्करे यं जना सर्वदा स्वात्मविनाशनाय स्मरेत् पीडिता पूर्णकृत्यो भवेत् यत्प्रसादाच्च तं सत्यनारायणं विष्णुमीशं भजे वाञ्छितं दुर्लभं यो ददाति प्रभु साधवे स्वात्मभक्ताय भक्तिप्रिया सर्वभूताश्रयं तं हि विश्वम्भरं सत्यनारायणं विष्णुमीशं भजे ब्राह्मणसाधु वैश्यश्च तुङ्गध्वजो ये भवन्ति श्रुता यस्य भक्त्यामरा लीलया यस्य विश्वं ततं तं विभुं सत्यनारायणं विष्णुमीशं भजे येन च ब्रह्मबालतृणं धार्यते सृज्यते पाल्यते सर्वमेतज्जगत् भक्तभावप्रियं श्रीदयासागरं सत्यनारायणं विष्णुमीशं भजे सर्वकामप्रदं सर्वदा सत्प्रियं वन्दितं देववृन्दैर्वनीन्द्रार्चितं पुत्रपौत्रादि सर्वेष्टदं शाश्वतं सत्यनारायणं विष्णुमीशं भजे अष्टकं सत्यदेवस्य भक्त्या नरा भावयुक्तो मुदाय स्त्रीसन्ध्यं पठेत् तस्य नश्यन्ति पापानि तेनाग्निना इन्धनानीव शुष्कानि सर्वाणि वै आदिदेवं जगत्कारणं श्रीधरं लोकनाथं विभुं व्यापकं शङ्करं सर्वभक्तेष्टदं मुक्तिदं माधवं सत्यनारायणं विष्णुमीशं भजे सर्वदा लोककल्याणपारायणं देवगोपीपृच्छार्थसद्विग्रहम् दीनहीनात्मभक्ताश्रयं सुन्दरं सत्यनारायणं विष्णुमीशं भजे दक्षिणे यस्य गङ्गा शुभाशोभते राजते सारमायस्य वामे सदा यप्रसन्नाननो भाति भव्यश्च तं सत्यनारायणं विष्णुमीशं भजे सङ्कटे सङ्करे यं जना सर्वदा स्वात्मविनाशनाय स्मरेत् पीडिता पूर्णकृत्यो भवेत् यत्प्रसादाच्च तं सत्यनारायणं विष्णुमीशं भजे वाञ्छितं दुर्लभं यो ददाति प्रभु साधवे स्वात्मभक्ताय भक्तिप्रिया सर्वभूताश्रयं तं हि विश्वम्भरं सत्यनारायणं विष्णुमीशं भजे ब्राह्मणसाधु वैश्यश्च तुङ्गध्वजो ये भवन्ति श्रुता यस्य भक्त्यामरा लीलया यस्य विश्वं ततं तं विभुं सत्यनारायणं विष्णुमीशं भजे येन च ब्रह्मबालतृणं धार्यते सृज्यते पाल्यते सर्वमेतज्जगत्
भक्तभावप्रियं श्रीदयासागरं सत्यनारायणं विष्णुमीशं भजे सर्वकामप्रदं सर्वदा सत्प्रियं वन्दितं देववृन्दैर्वनीन्द्रार्चितं पुत्रपौत्रादि सर्वेष्टदं शाश्वतं सत्यनारायणं विष्णुमीशं भजे अष्टकं सत्यदेवस्य भक्त्या नरा भावयुक्तो मुदाय स्त्रीसन्ध्यं पठेत् तस्य नश्यन्ति पापानि तेनाग्निना इन्धनानीव शुष्कानि सर्वाणि वै आदिदेवं जगत्कारणं श्रीधरं लोकनाथं विभुं व्यापकं शङ्करं सर्वभक्तेष्टदं मुक्तिदं माधवं सत्यनारायणं विष्णुमीशं भजे सर्वदा लोककल्याणपारायणं देवगोपीपृच्छार्थसद्विग्रहं दीनहीनात्मभक्ताश्रयं सुन्दरं सत्यनारायणं विष्णुमीशं भजे दक्षिणे यस्य गङ्गा शुभा शोभते राजते सारमा यस्य वामे सदा यप्रसन्नाननो भाति भव्यश्च तं सत्यनारायणं विष्णुमीशं भजे सङ्कटे सङ्गरेयं जना सर्वदा स्वात्मविनाशनाय स्मरेत् पीडिता पूर्णकृत्यो भवेत् यत्र सादाच्च तं सत्यनारायणं विष्णुमीशं भजे वाञ्छितं दुर्लभं यो ददाति प्रभु साधवे स्वात्मभक्ताय भक्तिप्रिया सर्वभूताश्रयं तं हि विश्वम्भरं सत्यनारायणं विष्णुमीशं भजे ब्राह्मणसाधु वैश्यश्च तुङ्गध्वजो ये भवन्ति श्रुता यस्य भक्त्यामरा लीलया यस्य विश्वं ततं तं विभुं सत्यनारायणं विष्णुमीशं भजे येन च ब्रह्मबालतृणं धार्यते सृज्यते पाल्यते सर्वमेतज्जगत् भक्तभावप्रियं श्रीदयासागरं सत्यनारायणं विष्णुमीशं भजे सर्वकामप्रदं सर्वदा सत्प्रियं वन्दितं देववृन्दैर्वनीन्द्रार्चितं पुत्रपौत्रादि सर्वेष्टदं शाश्वतं सत्यनारायणं विष्णुमीशं भजे अष्टकं सत्यदेवस्य भक्त्या नरा भावयुक्तो मुदाय स्त्रीसन्ध्यं पठेत् तस्य नश्यन्ति पापानि तेनाग्निना इन्धनानीव शुष्कानि सर्वाणि वै आदिदेवं जगत्कारणं श्रीधरं लोकनाथं विभुं व्यापकं शङ्करं सर्वभक्तेष्टदं मुक्तिदं माधवं सत्यनारायणं विष्णुमीशं भजे सर्वदा लोककल्याणपारायणं देवगोपीपृच्छार्थसद्विग्रहं दीनहीनात्मभक्ताश्रयं सुन्दरं सत्यनारायणं विष्णुमीशं भजे दक्षिणे यस्य गङ्गा शुभा शोभते राजते सारमा यस्य वामे सदा
य प्रसन्नाननो भाति भव्यश्च तं सत्यनारायणं विष्णुमि संभजे संकटे संगरे यं जना सर्वदा स्वात्मविनाशनाय स्मरेत् पीडिता पूर्णकृत्यो भवेत् यत्र सादाच्च तं सत्यनारायणं विष्णुमि संभजे वाञ्छितं दुर्लभं यो ददाति प्रभु साधवे स्वात्मभक्ताय भक्तिप्रिया सर्वभूताश्रयं तं हि विश्वम्भरं सत्यनारायणं विष्णुमि संभजे ब्राह्मणा साधु वैश्यश्च तुङ्गध्वजो ये भवन्ति श्रुता यस्य भक्त्यामरा लीलया यस्य विश्वं ततं तं विभुं सत्यनारायणं विष्णुमि संभजे येन च ब्रह्मबालतृणं धार्यते सृज्यते पाल्यते सर्वमेतज्जगत् भक्तभावप्रियं श्रीदयासागरं सत्यनारायणं विष्णुमि संभजे सर्वकामप्रदं सर्वदा सत्प्रियं वन्दितं देववृन्दैर्वनीन्द्रार्चितं पुत्रपौत्रादि सर्वेष्टदं शाश्वतं सत्यनारायणं विष्णुमि संभजे अष्टकं सत्यदेवस्य भक्त्या नरा भावयुक्तो मुदाय स्त्रीसन्ध्यं पठेत् तस्य नश्यन्ति पापानि तेनाग्निना इन्धनानि शुष्कानि सर्वाणि वै आदिदेवं जगत्कारणं श्रीधरं लोकनाथं विभुं व्यापकं शङ्करं सर्वभक्तेष्टदं मुक्तिदं माधवं सत्यनारायणं विष्णुमि संभजे सर्वदा लोककल्याणपारायणं देवगोपीपृच्छार्थसद्विग्रहं दीनहीनात्मभक्ताश्रयं सुन्दरं सत्यनारायणं विष्णुमि संभजे दक्षिणे यस्य गङ्गा शुभाशोभते राजते सारमायस्य वामे सदा य प्रसन्नाननो भाति भव्यश्च तं सत्यनारायणं विष्णुमि संभजे संकटे संगरे यं जना सर्वदा स्वात्मविनाशनाय स्मरेत् पीडिता पूर्णकृत्यो भवेत् यत्र सादाच्च तं सत्यनारायणं विष्णुमि संभजे वाञ्छितं दुर्लभं यो ददाति प्रभु साधवे स्वात्मभक्ताय भक्तिप्रिया सर्वभूताश्रयं तं हि विश्वम्भरं सत्यनारायणं विष्णुमि संभजे ब्राह्मणा साधु वैश्यश्च तुङ्गध्वजो ये भवन्ति श्रुता यस्य भक्त्यामरा लीलया यस्य विश्वं ततं तं विभुं सत्यनारायणं विष्णुमि संभजे येन च ब्रह्मबालतृणं धार्यते सृज्यते पाल्यते सर्वमेतज्जगत् भक्तभावप्रियं श्रीदयासागरं सत्यनारायणं विष्णुमि संभजे सर्वकामप्रदं सर्वदा सत्प्रियं वन्दितं देववृन्दैर्वनीन्द्रार्चितं
पुत्रपौत्रादि सर्वेष्टदं शाश्वतं सत्यनारायणं विष्णुमीशं भजे। अष्टकं सत्यदेवस्य भक्त्या नरा भावयुक्तो मुदाय स्त्रीसन्ध्यं पठेत् तस्य नश्यन्ति पापानि तेनाग्निना इन्धनानीव शुष्कानि सर्वाणि वै। आदिदेवं जगत्कारणं श्रीधरं लोकनाथं विभुं व्यापकं शङ्करम् सर्वभक्तेष्टदं मुक्तिदं माधवं सत्यनारायणं विष्णुमीशं भजे। सर्वदा लोककल्याणपारायणं देवगोपीप्रच्छार्थसद्विग्रहम् दीनहीनात्मभक्ताश्रयं सुन्दरं सत्यनारायणं विष्णुमीशं भजे। दक्षिणे यस्य गङ्गा शुभा शोभते राजते सा यस्य वामे सदा य प्रसन्नाननो भाति भव्यश्च तं सत्यनारायणं विष्णुमीशं भजे। सङ्कटे सङ्करे यं जना सर्वदा स्वात्मविनाशनाय स्मरेत् पीडिता पूर्णकृत्यो भवेत् यत्प्रसादाच्च तं सत्यनारायणं विष्णुमीशं भजे। वाञ्छितं दुर्लभं यो ददाति प्रभु साधवे स्वात्मभक्ताय भक्तिप्रिया सर्वभूताश्रयं तं हि विश्वम्भरं सत्यनारायणं विष्णुमीशं भजे। ब्राह्मणः साधु वैश्यश्च तुङ्गध्वजो ये भवन्ति श्रुता यस्य भक्त्यामरा लीलया यस्य विश्वं ततं तं विभुं सत्यनारायणं विष्णुमीशं भजे। येन च ब्रह्मबालतृणं धार्यते सृज्यते पाल्यते सर्वमेतज्जगत् भक्तभावप्रियं श्रीदयासागरं सत्यनारायणं विष्णुमीशं भजे। सर्वकामप्रदं सर्वदा सत्प्रियं वन्दितं देववृन्दैर्वनीन्द्रार्चितं पुत्रपौत्रादि सर्वेष्टदं शाश्वतं सत्यनारायणं विष्णुमीशं भजे। अष्टकं सत्यदेवस्य भक्त्या नरा भावयुक्तो मुदाय स्त्रीसन्ध्यं पठेत् तस्य नश्यन्ति पापानि तेनाग्निना इन्धनानीव शुष्कानि सर्वाणि वै। आदिदेवं जगत्कारणं श्रीधरं लोकनाथं विभुं व्यापकं शङ्करम् सर्वभक्तेष्टदं मुक्तिदं माधवं सत्यनारायणं विष्णुमीशं भजे। सर्वदा लोककल्याणपारायणं देवगोपीप्रच्छार्थसद्विग्रहम् दीनहीनात्मभक्ताश्रयं सुन्दरं सत्यनारायणं विष्णुमीशं भजे। दक्षिणे यस्य गङ्गा शुभा शोभते राजते सा यस्य वामे सदा य प्रसन्नाननो भाति भव्यश्च तं सत्यनारायणं विष्णुमीशं भजे। सङ्कटे सङ्करे यं जना सर्वदा स्वात्मविनाशनाय स्मरेत् पीडिता पूर्णकृत्यो भवेत् यत्प्रसादाच्च तं
सत्यनारायणं विष्णुमीशं भजे। वाञ्छितं दुर्लभं यो ददाति प्रभु साधवे स्वात्मभक्ताय भक्तिप्रिया। सर्वभूताश्रयं तं हि विश्वम्भरं सत्यनारायणं विष्णुमीशं भजे। ब्राह्मणसाधु वैश्यश्च तुङ्गध्वजो ये भवन्ति श्रुता यस्य भक्त्यामरा। लीलया यस्य विश्वं ततं तं विभुं सत्यनारायणं विष्णुमीशं भजे। येन च ब्रह्मबालतृणं धार्यते सृज्यते पाल्यते सर्वमेतज्जगत्। भक्तभावप्रियं श्रीदयासागरं सत्यनारायणं विष्णुमीशं भजे। सर्वकामप्रदं सर्वदा सत्प्रियं वन्दितं देववृन्दैर्वनीन्द्रार्चितं। पुत्रपौत्रादि सर्वेष्टदं शाश्वतं सत्यनारायणं विष्णुमीशं भजे। अष्टकं सत्यदेवस्य भक्त्या नरा भावयुक्तो मुदाय स्त्रीसन्ध्यं पठेत्। तस्य नश्यन्ति पापानि तेनाग्निना इन्धनानीव शुष्कानि सर्वाणि वै। आदिदेवं जगत्कारणं श्रीधरं लोकनाथं विभुं व्यापकं शङ्करं सर्वभक्तेष्टदं मुक्तिदं माधवं सत्यनारायणं विष्णुमीशं भजे। सर्वदा लोककल्याणपारायणं देवगोपीपृच्छार्थसद्विग्रहं दीनहीनात्मभक्ताश्रयं सुन्दरं सत्यनारायणं विष्णुमीशं भजे। दक्षिणे यस्य गङ्गा शुभा शोभते राजते सारमा यस्य वामे सदा। य प्रसन्नाननो भाति भव्यश्च तं सत्यनारायणं विष्णुमीशं भजे। सङ्कटे सङ्गरेयं जना सर्वदा स्वात्मविनाशनाय स्मरेत् पीडिता। पूर्णकृत्यो भवेत् यत्र सादाच्च तं सत्यनारायणं विष्णुमीशं भजे। वाञ्छितं दुर्लभं यो ददाति प्रभु साधवे स्वात्मभक्ताय भक्तिप्रिया। सर्वभूताश्रयं तं हि विश्वम्भरं सत्यनारायणं विष्णुमीशं भजे। ब्राह्मणसाधु वैश्यश्च तुङ्गध्वजो ये भवन्ति श्रुता यस्य भक्त्यामरा। लीलया यस्य विश्वं ततं तं विभुं सत्यनारायणं विष्णुमीशं भजे। येन च ब्रह्मबालतृणं धार्यते सृज्यते पाल्यते सर्वमेतज्जगत्। भक्तभावप्रियं श्रीदयासागरं सत्यनारायणं विष्णुमीशं भजे। सर्वकामप्रदं सर्वदा सत्प्रियं वन्दितं देववृन्दैर्वनीन्द्रार्चितं। पुत्रपौत्रादि सर्वेष्टदं शाश्वतं सत्यनारायणं विष्णुमीशं भजे। अष्टकं सत्यदेवस्य भक्त्या नरा भावयुक्तो मुदाय स्त्रीसन्ध्यं पठेत्। तस्य नश्यन्ति पापानि तेनाग्निना इन्धनानीव शुष्कानि सर्वाणि वै। इति श्रीसत्यनारायणाष्टकं सम्पूर्णम्।